भगवद्गीता अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलं मदशाखम् अश्वत्थं राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविदो अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाळाः अधश्चमूलायनुसन्ततानि गर्भाणुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नाथो न चार्णे न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् अशङ्गसस्तेह दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गदाना विवर्तन्ति भूयः तमेव चायं पुरुषं प्रपद्ये यतः प्रवृत्तिः परसत्पुराणि